विष्णुविजयस्तोत्रम् श्रीगणेशाय नमः। देवावचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय। निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भ यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार। स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि। ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं। ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं। य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाच्छ्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो
नमोऽस्तु बुद्धाय च दैत्यमोहिनी मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिनी मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च
रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं
त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्
अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवावचुः न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो
नमोऽस्तु बुद्धाय च दैत्यमोहिनी मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं यदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मीणरूपेण च देवदेवता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचरख्यं न भाति विश्वं त्वदृचे च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं ततो विष्णुप्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं संवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।